श्री परमात्मने नमः अथ त्रयोदशो अथ क्षेत्र क्षेत्र योगः अर्जुन उवाच प्रकृतिम् पुरुषञ्चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानन्येयञ्च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतत्यो वेति तम् प्राहुः क्षेत्रज्ञ इति तत् क्षेत्रज्ञम् क्षेत्रज्ञञ्चापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानम् यत्तज्ञानम् मतम् मम तत्क्षेत्रैयच्च यादृक् च यद्विकार्यतश्च यत् स चयो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियानि दशकै च दशकञ्च पञ्च चेन्द्रियगोचराः इच्छाद्वेषः सुखम् दुःखम् सङ्घातश्चेतना धृतिः एतत् समासेन सविकारमुदाहृतम् अमानित्वमदं अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म दुःखतोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यम् च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरते जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानैयदतोऽन्यथा ज्ञेयै यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परम् ब्रह्म न सत्तन् न सत्तन्नासदुच्यते सर्वतः प्राणिपादम् तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्यतिष्ठति सर्वेन्द्रियगुणभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्ववृच्छैव

ष्ठितम् भूतभर्तृ च तञ्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्ञोतिः तमसः परमुच्यते ज्ञानन्येयज्ञानगम्यम् हृदि सर्वस्य वष्ठितम् इति क्षेत्रम् तथा ज्ञानम् ज्ञेयम् चोक्तम् समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिम् पुरुषम् चैव विकारां च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्य कारण कर्तृत्वे हेतु प्रकृति रुच्यते पुरुष सुख भोक्तृत्वे हेतु रुच्यते पुरुष प्रकृतिस्थो स्थो हि भुंक्ते प्रकृति ज्ञान गुण जान गुणान कारणं गुण गुण सदसत्यो निजन्मसु अप उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एव वेति पुरुषम् प्रकृतिम् च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वानेभ्यः उपसते तेऽपि चातितरन्त्येव मृत्युम् श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वम् स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तम् परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति पश्यन् हि सर्वत्र समवस्थितमीश्वर न ही नस्थ्यात्मनात्मा तथो याति परांगति प्रकृत कर्मा क्रियमानानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यथा भूतपृथक् भावं एकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतम् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे

ये विदुर्यान्ति ते परम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योग शास्त्रे श्री कृष्णार्जुन संवादे क्षेत्र नाम त्रयोदशोऽध्यायः ॐ परमात्मने नमः अथ चतुर्थो चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परम् भूयः प्रवक्ष्यामि ज्ञानाज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे पराम् मितो गताः इदज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महत् ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौंतेय मूर्तय संभवन्तियाः तासां ब्रह्म महत्योनिः अहं बीजप्रदः पिता सत्वं रजसमयिति गुणाः प्रकृति संभवाः निभत्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वम् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरगा रजो, रजो विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् <coughs> तमस्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्ने बध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्च

कर्म नाम शमस्प्रुहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन सत्वे प्रवृद्धेतु प्रलययाति याति तदोथम विधा लोका अमला प्रतिपथ्य रजसी प्रलय गर्म संग जायते तथा प्रलीनस्तमसी स्तमसी मूठयो न कर्मणः सुकृतस्याहुः सात्विकम् निर्मलं फलम् रजसस्तु फलं दुःखम् अन्यानम् सत्वा फलम् सत्त्वा सञ्जायते रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वम् गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्युगनवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यं नान्यम् कर्तारं यदा दृष्टानुपश्यति घुनेभ्यश्च परौ वेति मद्भावम् सोऽधि गच्छति गुणानेतान तीत्यत्रिन देही देहसमुद्भवान जन्म मृत्यु जरा दुखैः मृतमश्नुते <coughs> अर्जुन उवाच कैलिङ्गैस्त्रेण गुणानेतान अतीतो भवति प्रभो किमाचारकखतं चैतां त्रीन्गुणानतिवर्तते श्रीभगवानुवाच प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव न द्वेष्टिः सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति निङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मे पुत्रारिपक्षयोः सर्वारम्भक्परित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतुष्ठाहम् अमृत अमृतस्याव्ययस्य शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमथः शाखम् अश्वत्थम् प्राहुरव्ययम् छन्धांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अथश्चोद्वम् प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनोष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादे च सम्प्रतिष्ठा अश्वत्थमेनम् सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदम् तत् परिमागितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यम् पुरुषम् प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञैः गच्छन्त्यमूढाः पदमौ व्ययम् न तद्भसयते सूर्यः न शशाङ्को न पावकः यद्धत्वा न निवर्तन्ते परमम् मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कषति शरीरै यदवाप्नोति यच्छाप्युत्क्रामतीश्वरः गृही सह्याति वायुर्गन्धानि वा शयात् रसनङ्घ्रानमेव च अधिष्ठायमनश्चायम् वषयानुपसेवते <coughs> उत्क्रामन्तम् तिथिर्वापि भुञ्जानो वागुणान्वितम् विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनम् पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानः नैनम् पश्यन्त्यचेतसः यदादित्यगतम् तेजः जगद्भासयतेऽखिलम् यच्छन्द्रमसि यच्चाग्नौ तत्तेजो गामाविश्य च भूतानि धारयाम्यह मोचसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहो वैश्वानरो भूत्वा प्राणिनाम् देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नञ्चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमकोहनम् स्मृतिज्ञानमपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत्वेदविदेव चाहम् त्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोक त्रयमावश्य भिपर्त्यव्यय ईश्वर यस्माक्षरमतीतोहम् अक्षरादपि चोत्तमः अतोस्मि लोके वेदेच च प्रथितः पुरुषोत्तमः यो मामेव जानाति पुरुषोत्तमं स सर्वविद्भजति सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नख एतत् भुत्वा बुद्धिमान् स्यात् कृत् कृत्कृत्यश्च भारत ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसौवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ षोडशोऽध्यायः दैवासुरसम्पत् श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः धानन्दमशयज्ञश्च स्वाध्ययस्तप आर्जवम् अहिंसा क्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुत्वम् मार्दवम् ह्रीरचाप्पलम् तेजः क्षमाधृती शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन्तीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अन्यानञ्चाभिजातस्य पार्थः सम्पदमासुरीम् दैवीसम्पत् विमोक्षाय निबन्धा सा दाह्यासुरी सम्पदम् दैवीम् अभिजातोऽसि पाण्डव ौभूत सर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशस्तरशः प्रोक्तः आसुरं पाठमे शृणु प्रवृतिंच निवृत्तिञ्च जना न विदुरासुराः न शौचोन्नापि चाचारः न सत्यं तेषु विद्यते असत्यम प्रतिष्ठन्ते जगदाहुरनीश्वरं अपरस्परसंभूतं किमन्यत् कामहैतुकं एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतोहिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहा गृहीत्वा सद्ग्राहान् प्रवर्तन्ते चिव्रताः चिन्तामपरिमेयान् च प्रलयान् कामोपभोगपरमाहा एतावदिति निश्चिताः आशापाशतैबद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमम् प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनर्ष्ये चापरानपि ईश्वरोऽहमहम् भोगी सिद्धोऽहम् बलवान् सुखी आढ्योऽजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षये दास्यामि मोदिष्ये इत्यविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्तः कामभोगेषु पतन्ति नरकेषु चौ आत्मसम्भावितास्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते विधिपूर्वकम् अहङ्कारम् बलम् दर्भम् कामम् क्रोधम् च संश्रिताः मामात्मपरदेहेषु प्रद्वषन्तोऽभ्यसूयकाः तानहं द्विषत क्रूरान् संसारेषु न राथमान् क्षिपाम्यजश्रमशुभान् आसुरिष्वेव योनिषु आसुरी, आसुरी योनिमापन्नाः मूठा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय या ततो यान्त्यध्वमा त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः कामः क्रोधस्तथा लोपः तस्मादेतत्त्रयन्त्यचेत् एतै विमुक्तः कौन्तेय तमोद्वारे इश्त्री भीरनरहा आचरत्यात्मनः श्रेयः तदोयती परांगतिम् यशात्रविधिमुच्छियः वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न तस्मात् तस्माच्छास्त्रम् प्रमानन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः ओम श्री परमात्मने नमः अथ सप्तदशोऽध्यायः श्रद्धा श्रद्धात्रय विभाग योगः अर्जुन उवाच एशास्त्र विधिमुत्सृज्य यजन्ते श्रद्धयान्विताः

श्रद्धामयोऽयम् पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेथान् भौतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितम् घोरम् तप्यन्ते एतपोजनाः दम्भाहङ्कारसंयुक् कामरागबलान्विताः कर्षयन्तः शरीरस्थम् भूतग्राममचेतसः माञ्चैवान्तः शरीरस्थम् तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथादानं तेषां वेदमिमं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहारः सात्विकप्रियाः कट्वं ललवनात्युष्णत्तीक्ष्णरुक्षविदाहिनः आहार राजसस्यष्टाः दुःखशोकामयः प्रदाः यातयामङ्गतरसम् पूतिपर्युषितम् च यत् उच्छिष्टमपि चामेध्यम् ठोजनम्

अभिसंधायतु फलम् दंभातमपि चैव यत् इज्यते भरत श्रेष्ठ तयज्ञो विधि विधिहीनम सृष्टानं मंत्रहीनम दक्षिणं श्रद्धा विरहितयज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञपूजनं द्विजगुरुप्राज्ञपूजनम् शौचमार्चवम् ब्रह्मचर्यमहिंसा च शारीरम् तप उच्यते अनुद्वेगकरौ वाक्यम् स च यत् स्वाध्यायाभ्यसनम् चैव वाङ्मयन्तपु उच्यते मनःप्रसादः सौम्यत्वम् मौनमात्वविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तम् त्रिविधन्नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकम् परिचक्षते सत्कारमानकूजार्थम् तपोदम्फेन चैवयत् क्रियते तदिह प्रोक्तम् राजसञ्चलमध्रुवम् मूढग्राहेनात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थो वा तत्तामसमुदाहृतम् यमिति यद्धानम् दीयतेऽनुपकारिणे देशोकाले च पात्रे च तद्दानम् सात्विकम् स्मृतम् यत्तु प्रत्युपकारार्थम् फलमुद्दिश्य वा पुनः दीयते च परिकृष्टं तद्दानं राजसंस्कृतं आदेशकाले यत्दानं अपात्रिभ्यश्च दियते असत्कृत्मवत् असत्कृतमवज्ञातं तत्तामसमुदाहृतम् पून्तच्चदिति निर्देशः ब्रह्मणः त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश यज्ञाश विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदान प्रवर्तन्ते विधानोक्ताः सततम् ब्रह्मवादिना तदेत्यनभिसन्धाय दान क्रिया च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसिदाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयम् सदित्येवाभिधीयते अश्रद्धया हुतम् दत्तम् तपस्तप्तम् कृतम् च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य चहृषी केश पृथक् केशिनिषूदन श्रीभगवानुवाच काम्यानाम् कर्म नान्यासम् सन्न्यासम् कवयो विदुः सर्वकर्मफलत्यागम् प्राहुस्त्यागो विचक्षणाः त्याज्यम् दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्यज्याजमिति चापरे नत्याजमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरत सत्तम त्यागो हि पुरुषौ व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म नत्याज्यङ्कार्यमेव तत् यज्ञोधानम् तपश्चैव पावनानि मनीषिणा एतान्यपि तु कर्माणि सङ्गम् त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितम् मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः मसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभ्यजेत् भजात स कृत्वा राजसन् नैव त्यागफलभेत् कार्यमित्येव यत्कर्म नियतम् क्रियतेऽर्जुन सङ्गम् त्यक्त्वा फलम् चैव सत्यागसात्विको मतः न द्वेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्वस्म त्यागी सत्वसमावष्टः मेधावी चिन्न संशयः <coughs> न देह वृथा शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टम् मिश्रम् च त्रिविधम् कर्म नः फलम् भवत्यत्यागिनाम् प्रीत्य न तु सन्न्यासिनाम् क्वचित् पञ्चैतानि महाबाहो कारणानि निबोधमे साङ् ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणम् च पृथक्विधम् विविधाश्च पृथक् चेष्टाः दैवम् चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्येत् मनोभिर्यत् मनो कर्म प्रारभते नरः न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवम् सति कर्तारम् आत्मानम् केवलम् तु यः पश्यत्य न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमा लोका न हन्ति न निबध्यते ज्ञानन्येयम् परिज्ञाता त्रिविधा कर्मचोदना करणम् कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः ज्ञानम् कर्म च कर्ता च त्रिथैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृनुतान्यपि सर्वभूतेषु येनैकम् भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तन्नौ विद्धिसत्विकम् पृथक्त्वेन तु यज्ञानम् नानाभावान् पृथक्वितान् वेति सर्वेषु भूतेषु तन्यानौ विद्धिराचसम् यत्तु कृत्स्नवदेकस्मिन् कार्ये सत्तमहैतुकम् अतत्वादल्पम् तत्तामसमुदाहृतम् <laughs> नियतं सङ्गरहितम् अरागत्वशकृतम् अफलप्रेप्सुनाकर्म यत्तत्सात्विकमुच्यते यत्तु कामेऽसुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासम् तत्रा च समुदाहृतम् हिंसाम् अनपेक्षच च पौरुषम् मोहादारभ्यते कर्म यत्ततामसमुच्यते मुक्तसङ्गो नहो धृत्युत्साहसमन्वितः सिद्धो निर्विकारः कर्ता उच्यते रागी कर्म फल प्रेपु लुब्धो हिंसात्मको शुचि हर्ष शोकाध कर्ता राति अयुक्त प्राकृत नैषति कोलसः वषादि दीर्घसूत्री च कर्ता तामस उच्यते बुद्धे भेदम् धृतेश्चैव गुणतस्त्रिविधम् शृणु रोच्यमानमशेषण पृथक्त्वेन धनञ्जय च निवृत्

धर्मम् धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा प्रार्थतामसी धृत्यायया धारयते योगेना व्यभिचारिण्या स पाथसात्वी यु धर्म काम दृक्त्याय तेर्जुन प्रसंगे नलाकांक्षी धुति पाथराजस यया स्वप्नम् भयम् शोकम् वषादम् मदमेव च न विमुञ्चति दुर्मेधाः दुधिस्सा पार्थतामसि सुखम् त्रिधानीम् त्रिविधम् शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तम् च निगच्छति यत्तदग्रेवषमिव परिणामे मृतोपमम् तत् सुखम् सात्त्विकम् प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृथोपमम् परिणामे वृषमिव तत्सुखम् राजसंस्मृतम् यदग्रे चानुबन्धे च चा, सुखम् मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवषु वा पुनः सत्त्वम् प्रकृतिचैर्मुक्तम् यदेभिः स्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविषाम् शूद्राणाञ्च परन्तप कर्माणि

ज्ञानो विज्ञान आस्तिक्यम् ब्रह्म कर्म स्वभावचम् शौर्यम् ते चोद्धुतिर्दाक्षम् युद्धे चाप्यपनायनम् दानमीश्वरभावश्च क्षोत्रम् कर्म स्वभावचम् कृषिगौ रक्ष्यवानिच्छ्यम् वैश्यकर्मस्वभावचम् परिचर्यात्मकम् कर्म शूद्रस्य पि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिल्लभते नरः स्वकर्म निरतः सिद्धिम् यथा विन्दति तच्छृनु यत्तप्रवृत्तिभूतानाम् येन सर्वमिदन्ततम् ततम् नाथमभ्यच्य सिद्धि विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठिता स्वभावनियतम् कर्म कुर्वन्नाप्नोति किल्बिषम् सहजम् कर्म कौन्तेय सदोषमपि न त्यचेत् सर्वारम्भाहि दोषेण धूमेनाग्निरिवावृताः असक्त बुद्धि जितात्मा विगत स्पृह नैष्कर्म्य सिद्धि परमा संन्यासेनाधिगच्छति सिद्धि यथा ब्रह्म तथा निबोध मे समासेनैव कौन्तेय नष्ठा ज्ञानस्य या परा बुद्ध्या

अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्म कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिल्लभथे पराम् भक्त्या <ठ्थियामा> मामभिजानाति यावान्यच्छास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपार्श्वयः मत्प्रसादादवाप्नोति शाश्वतम् पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततम् भव मच्चित्तः सर्वदुर्गानि अथ चेत्त्वमहङ्कारात् न शोषसि विनङ्क्ष्यसि यद अहंकारम आश्रित्य नयोत्स्य इति मञ्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्थानियुक्षति स्वभावजेन कौन्तेय निर्बद्धस्वेन कर्मणा कर्तुनिच्छसि यन्मोहः करिष्यस्य वशोपितत ईश्वरः सर्वभूतानाम् हृद्देशेषु न तिष्ठति भ्रामयन् सर्वभूतानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् पराम् शान्तिम् स्थानम् प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातम् गुह्या गुह्यतरम् मया विमृशैतदशेषण यथेचसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमौ वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तः मद्याजीमान् नमस्कुरु मा मे वैष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरनौ व्रज अहं त्वा सर्वपापिभ्यः मोक्षयिष्यामि मा शुचः इदं ते तपस्काय भक्ताय कदाचन न चाशुश्रूषवेवाचम् न च मायोभ्यसूयति य परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्यसंशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च इमम् धर्म्यम् सौवादमावयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणा कच्चिदेतच्छुतम् पार्थ चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोह स्मृतिर्लब्ध थ प्रसाद मैयाच्युत स्थितिस्म करिष्ये वचनम तव सञ्चय उवाच इत्यहौ वासुदेवस्य पार्थस्य च महात्मनः सौवादमिमम अद्भुतं अद्भुतम् रोमहर्षणम् व्यासप्रसादाच्छ्रुतवान् एतद्गुह्यतमहम् परं योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम् राजन् संस्मृत्य संस्मृत्य सौवादमिममद्भुतम् केशवाजुनयोः पुण्यम् हृष्यामिच्छ तच्च संस्मृत्य संस्मृत्य रूपमद्यद्भुतम् हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विचर्यो भूतिः ध्रुवानीतिर्मतिर्ममा ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याययोगशास्त्रे श्रीकृष्णार्जुनसौवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः